त्रिगुणाकारम् त्रिनेत्रं च त्रि आयुधम् त्रिजन्मपापसंवारम् एकबिल्वं शिवार्पणम् तटाकं दर्निक्षेपम् ब्रह्मस्थाप्य शिवालये कोटिकन्या महादानम् एकविल्वं शिवार्पणम् काशीक्षेत्रनिवासञ्च कालभैरवदर्शनम् प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम् तुलसीबिल्वनिर्गुणी जम्बिरामकलं तथा पञ्चबिल्वमिति ख्यातम् एकबिल्वं शिवार्पणम् उमयास सिंदिवाहनमेवच भस्मलेपनं सर्वंगं हेकबिलवम शिवार्पणं त्रिशाखेर विल्वपत्रैश्च अचित्रै कोमले शुभे शिवपूजां करी शामी। एकैकबिल्वमात्रेण एक एक कोटियज्ञफलं भवेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम् मूलतो ब्रह्मरूपाय मध्य विष्णुरूपीने अग्रत शिव रूपाय एक बिल्व शिवार्पणम ओम नमः शिवाय श्री शिवाय